मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अग्रे किं सूत्रं पाठनीयम्? उदस्तास्तम्भोः पूर्वस्य इति खलु? उदस्तास्तम्भोः पूर्वस्य इति त्रिपदात्मकं सूत्रं वर्तते। सूत्रस्य अयमर्थः उदः परयोः स्तास्तम्भोः पूर्वसवर्णः स्यात् इति। अत्र अनुस्वारस्य यै परसवर्णः इति सूत्रेण सवर्णः इत्यनुवर्तते। यद्यपि तत्र परसवर्णः इति समस्तं पदं वर्तते, अथापि सवर्णः इत्येव अनुवृत्तिः भवति। कुतः इत्युक्ते अत्र पूर्वस्य इति शब्दस्य विद्यमानत्वात् उदस्तास्तम्भोः पूर्वस्य इत्यस्ति। तथा च पूर्वसवर्णः अत्र अपेक्षितः इति कृत्वा अत्र समासनिर्दिष्टम् अपि सवर्णग्रहणम् इह निष्कृष्य सम्बध्यते। अर्थात् एकदेशे एव स्वरितत्वं वर्तते इति कृत्वा स्वरितेनाधिकारः इति अनुवर्तनं क्रियते इति। उदः इति पञ्चमी विभक्तिः वर्तते। तथा च पञ्चमी विभक्तेः निर्देशात् तत्र किं भवति? तस्मादित्युत्तरस्य इति उदः परयोः इति लभ्यते। स्तास्तम्भोः इति द्विवचने वर्तते, अतः परयोः इति। तथा च तस्मादित्युत्तरस्य इति परिभाषया उदः परयोः इति। तथा च सूत्रार्थम् एवं वदति उदः परयोः स्तास्तम्भोः पूर्वसवर्णः स्यात् इति। अत्र पूर्वनिमित्तस्य उदः दकारस्य यः सवर्णः सः आदेशः स्यात् इत्यर्थः भवति। अर्थात् उदः परयोः स्तास्तम्भोः स्थाधातोः एवं स्तम्भधातोश्च पूर्वसवर्णः भवति। अर्थात् पूर्वनिमित्तः कः वर्तते? उदः इत्यत्र दकारः वर्तते। दकारनिमित्तः आदेशः अर्थात् दकारसवर्णः आदेशः भवति इत्यभिप्रायः। तथा च अत्र इदानीं किं भवति? स्तास्तम्भोः भवति इत्युक्ते स्था एवं स्तम्भ इति अनयोः सम्पूर्णस्य आदेशे प्राप्ते तत्र वक्ति आदेहे परस्य इति अन्या परिभाषा वर्तते। तथा च अनया परिभाषया आदेहे परस्य इत्यत्र किं वक्ति? परस्य यद्विहितं तस्य आदेहे बोध्यम् इति। तथा च आदेहे बोध्यम् इत्युक्तत्वात् अर्थात् स्था एवं स्तम्भ इत्यत्र सकारस्य भवति। आदिवर्णः कः वर्तते? सकारः वर्तते। स्था इत्यत्र सकारः, स्तम्भ इत्यत्रापि सकारः वर्तते। तथा च सकारस्यैव पूर्वसवर्णः भवति इति आपतितम्। इदानीम् अत्र पुनः एवं प्रश्नः भवति, भोः पूर्वसवर्णः इत्युक्तवन्तः। पूर्वसवर्णः इत्युक्ते पूर्ववर्णः कः वर्तते? उद् इत्यत्र दकारः वर्तते। दकारसवर्णः वर्णः आदेशः आगच्छति इत्यभिप्रायः। ननु उद् स्थानम् इत्यत्र सकारस्य पूर्वसवर्णविधौ पूर्वनिमित्तं दकारः, तत्सवर्णाश्च वर्णाः नाम त थ द ध नाः पञ्चैव। कुतः? दन्तस्थानसाम्यात् एवं स्पृष्टप्रयत्नसाम्याच्च। परन्तु लृतुलसानां दन्ताः इत्युक्तवन्तः, तत्र लृकारः सकारः न भवति। कुतः? लृकारः सकारश्च तयोः स्थानसाम्ये सत्वे अपि दकारस्य सवर्णः न भवति। कुतः? विवृतप्रयत्नत्वात्। अनयोः वर्णयोः लृकारस्य सकारस्य च विवृतप्रयत्नत्वं स्पृष्टप्रयत्नत्वं नास्ति। एवं लकारः अपि न भवति। कुतः? तस्य ईषत्स्पृष्टप्रयत्नत्वात्। तथा च एतदतिरिक्ताः सर्वे वर्णाः
भिन्नस्थानिकत्वात् दकारसवर्णाः न भवन्ति। एतदतिरिक्ताः वर्णाः अर्थात् ख ख ग ग ङ इत्यादयः सर्वे अपि। ततश्च पूर्वनिमित्तभूत दकारसवर्णाः नाम त थ द ध नाः पञ्चापि सकारस्य प्राप्ताः। तत्र स्थानीभूत सकारेण दन्तस्थानतः आन्तर्यस्य पञ्चसु अपि सत्वात् तत्र आभ्यन्तरप्रयत्नतः आन्तर्यस्य च पञ्चसु अभावात् पञ्चवर्णेष्वपि कुतः विवृतप्रयत्नवान् भवति सकारः, परन्तु एतेषां पञ्चानां वर्णानां स्पृष्टप्रयत्नः वर्तते। अतः स्पृष्टप्रयत्नत्वात् एते सवर्णाः न भवन्ति। अतः यत्र यत्र तावत् अर्थात् आन्तरतम्यपरीक्षायाम् उपयुज्यन्ते इति पूर्वं व्याख्यानं कृतं। बाह्यप्रयत्नाः आन्तरतमप्रयत्ने उपयोक्ष्यन्ते इति। यत्र आन्तरतमपरीक्षा भवति तत्र एतेषाम् उपयोगः भवति इति पूर्वं व्याख्यानं कृतं तुल्यास्य प्रयत्नम् इत्यादि सूत्रेषु। तथा च अत्र पञ्चसु अन्यतमव्यवस्थां कर्तुं तत्र भट्टोजिदीक्षितमहोदयः तत्र भवान् व्याख्यानं करोति। अत्र आघोषस्य महाप्राणस्य सस्य तादृश एव थकारः इति। अर्थात् आघोषस्य इत्यनेन श्वासविवारश्च गृह्येते। तथा च स्थानीभूतः तावत् सकारः आघोषः आघोषश्वासविवार महाप्राणप्रयत्नात्मक यत्नचतुष्टयवान् वर्तते सकारः। तस्य त थ द ध नेषु प्रथम तृतीय पंचमाः वर्णाः न साम्याः भवन्ति। कुतः इत्युक्ते तेषाम् अल्पप्राणत्वात्। नापि चतुर्थः वर्णः अर्थात् धकारः अपि न भवति। कुतः तस्य घोषनादसंवारप्रयत्नकत्वात्। द्वितीयस्तु तकारः वर्तते महाप्राणः थकारः आघोषश्वासविवार महाप्राणात्मक यत्नचतुष्टयवान् वर्तते थकारः। अतः स एव थकारः पूर्वनिमित्तभूतदकारसवर्णः सकारस्य भवति इत्यभिप्रायः। तथा च सकारस्य पूर्वसवर्णभूतदकारसदृशः नाम थकारः महाप्राणथकारः भवति। महाप्राणथकारः भवति चेत् तदा किं भवति? उद् स्थानम् इत्यत्र सकारः गच्छति, थकारः आगच्छति महाप्राणथकारः। तथा च उद् थ थानम् इति रूपं भवति। उद् थ तानम् इति। एवमेव अर्थात् इदानीम् अल्पप्राणतकारः एकः वर्तते, महाप्राणतकारः तकारौ द्वौ वर्तेते। उद् थ थानम् इत्यत्र थकारद्वौ। उत् इत्यत्र तत्र उदु इत्यस्ति यद्यपि दकारः वर्तते, दकारस्य किं कुर्मः इदानीं खरिचा इति तत्र किं भवति? दकारस्य उदु इत्यत्र विद्यमानदकारस्य खरिपरे जलां चरः स्युः इति उत्तरत्र वक्तिसूत्रं तस्य ज्ञापनं करोति। अत्र खरिचा इति खरिपरे जलां चरः स्युः अर्थात् खर्वर्णे परे। इदानीं थकारः महाप्राणः वर्तते तकारः, तथा च थकारः महाप्राणः वर्तते इति कृत्वा स च झल्वर्णः खर्वर्णः। अतः खर्वर्णस्य परे सत्वात् इदानीं पूर्वदकारस्य
चर्वर्णः चर्वर्णः नाम प्रथमवर्णः तथा च दकारस्य प्रथमवर्णः तकारः भवति तथा च उत् थ थानम् इति रूपं सिद्ध्यति। अत्र पाक्षिकः लोपः अर्थात् लोपः भवति झरो झरि सवर्णे इत्यस्ति सूत्रं। पूर्वमागतं जरो झरि सवर्णे कृष्णर्दिः इत्यत्र कृष्णर्दिः इत्यादि रूपसिद्धौ तत्र सूत्रम् आगतम् इति मन्ये। तत्र झरो झरि सवर्णे इत्यस्ति। झरो झरि सवर्णे अर्थात् झरः सवर्णे झरि परे लोपः। तथा च इदानीं तत्र किं भवति लोपः भवति। कस्य लोपः भवति? झरो झरि सवर्णे इति। सवर्णे झरि परे अर्थात् तत्र किं भवति? उदु तानम् इत्यत्र यद्यपि तत्र प्रथमतः खरीचा इति चर्त्वेन तकारे कृते सकारस्य पूर्वसवर्णे थकारे च कृते उत्थानम् इति एकतकारं द्विथकारञ्च रूपं सिद्धं भवति। एवमेव उत्तम्बनम् उत् तम्बनम् इत्यत्रापि उद् तम्बनम् इत्यत्रापि एवमेव रूपं कर्तव्यम्। तथा च तत्र सकार आदेशस्य थकारस्य एवं प्रथम थकारस्य लोपपक्षे सकार आदेशस्य थकारस्य तथा च तकारस्य नाम स एव थकारः महाप्राणः झरो झरि सवर्णे इति लोपे कृते तदा एकतकारः एकथकारः महाप्राणतकारः इति रूपद्वयं भवति। एकतकारम् एकं रूपम् एकथकारम् एकं रूपम् उत् थम्बनम् उत् तम्बनम् उत् स्थानम् इति रूपं भवति। अत्र प्रथमतकारस्य लोप अभावपक्षे एकतकारं द्वितकारञ्च रूपम् इति यदुक्तं तत् न भवति इति। कुतः? प्रथमथकारस्यापि करिचा इति चर्त्वं भवति खलु। खरिपरे जलां चरः स्युः इत्युक्तत्वात् तत्र प्रथमथकारस्य अर्थात् महाप्राणथकारस्य स्थानम् इत्यत्रापि थकारः वर्तते। तथा च तत्र खर्वर्णस्य परे विद्यमानत्वात् पूर्वथकारस्य महाप्राणथकारस्यापि किं स्यात्? चर्त्वं स्यात् इति चेत् तत्र चर्त्वं न भवति इत्यभिप्रायः। कुतः इत्युक्ते तत्र असिद्धत्वात् इति। असिद्धत्वात् तकारस्य असिद्धत्वात् अर्थात् यत् उदस्तास्तम्भोः पूर्वस्य इति सूत्रेण यः आगतः थकारः वर्तते सः थकारः अर्थात् अष्टमाध्याय चतुर्थपादे एकषष्टिसूत्रं वर्तते उदस्तास्तम्भोः इति। खरिचा इति सूत्रं तावत् अष्टमाध्याये चतुर्थपादे पञ्चपञ्चाशत् सूत्रं वर्तते। तथा च तत्र पूर्वसूत्रत्वात् पूर्वं प्रति परं शास्त्रम् असिद्धम् इत्युक्तत्वात् पूर्वं प्रति परं शास्त्रम् असिद्धम् तथा च असिद्धत्वात् किं न भवति? तत्र खरिचा इति चर्त्वं न भवति। भोः यदि अत्र चर्त्वं न भवति चेत् तदा उद् इत्यत्र विद्यमान दकारस्यापि चर्त्वं न भवति खलु। कुतः? थकारस्य असिद्धत्वात् इत्युक्ते भोः भवतु नाम इदानीं थकारः असिद्धः इति मन्यताम्। तत्र इदं सूत्रम् अर्थात् खरिच इति सूत्रं किं तेन सूत्रेण किं ज्ञायते? अत्र थकारः महाप्राणथकारः नास्ति, अपि तु
सकारः एव वर्तते इति तत्सूत्रं मनुते इति मन्यते। तदा सकारः अपि खर्वर्ण एव। कुतः शशसर् इत्यत्र सकारः अपि खर्वर्णे अन्तर्भवति। तथा च खर्वर्णे अन्तर्भूतत्वात् तत्र सकारे परे वर्तते इति कृत्वा अपि दकारस्य चर्त्वं भवत्येव खरिच इति। तथा च तत्र तकारः अल्पप्राणतकारः आगच्छति, परन्तु द्वितीयस्य अर्थात् महाप्राणथकारस्य प्रथमे विद्यमानमहाप्राणथकारस्य तत्र चर्त्वं न भवति। कुतः? तत्र किम् इदं सूत्रं किं मन्यते? अत्र यद्यपि तत्र सकारः एव वर्तते इति मन्यते, तथा च तत्र झल्वर्णस्य अभावात्। कुतः? जलां चरः स्युः इत्युक्तवान्। तत्र खरिच इति सूत्रे खरिपरे झलां चरः, तत्र सकारः झल्वर्णेषु नान्तर्भवति। अतः झल्वर्णेषु नान्तर्भवति वा? भवतु नाम भवति चेदपि तत्र न भवत्येव। तत्र तकारः सकारः सकारस्य चर्त्वं न भवत्येव इति कृत्वा तत्र तकारः एव तिष्ठति, तस्य थकारस्य चर्त्वं न आयाति इत्यभिप्रायः। चर्त्वं नायाति। तथा च उदुत्थानम् इति रूपं सिद्ध्यति, उत्थानम् एवं उत्थम्बनम् इति रूपं सिद्ध्यति इत्यर्थः। एवं अग्रिमसूत्रं वर्तते जयोः अन्यतरस्याम् इति। जयोः अन्यतरस्याम्, तत्र झयः इति पंचमी विभक्तिः। तथा च पंचमी विभक्तेः सत्वात् तत्र तस्मादित्युत्तरस्य इति परिभाषया परस्य इति अद्याहार्यं भवति। एवं हः इति षष्ठी विभक्तिः वर्तते। हः इति अर्थात् हस्य इत्यर्थः। एवमेव उदस्तास्तम्भोः पूर्वस्य इत्यतः पूर्वस्य इत्यनुवर्तते। एवं अनुस्वारस्य ययि परसवर्णः इति सूत्रात् सवर्णः इति च अनुवर्तते। तदाह तत्र झयपरस्य हस्य पूर्वसवर्णः वा स्यात् अन्यतरस्याम् इत्यस्ति, अतः वा इति लभ्यते। तथा च वा स्यात् इति। अत्र उदाहरणं भवति वाग्घरिः इति। वाग्घरिः अत्र पश्यतु, वाच् इति चकारान्तः शब्दः। वाच् इति चकारान्तः वर्तते। वाच् इत्यत्र किं भवति? कुत्वं भवति तस्य। चोक्कुः इति कुत्वं भवति। तथा च कुत्वे सति किं भवति? वाक् इति भवति। वाक् इत्यवस्थायां जलां जशोन्ते इति पूर्वमेव उक्तवान् वागीशः इति। तत्र ककारस्य किं भवति? गकारः भवति। तथा च वाग् हरिः इति वर्तते। इदानीं हकारस्य पूर्वसवर्णविधिः क्रियते। अर्थात् पूर्वनिमित्तवर्णः पूर्ववर्णः नाम गकारः। गकारसदृशः वर्णः कुतः? झयपरस्य झैवर्णः नाम गकारः। तत्र परस्य हस्य नाम हरिः इत्यत्र विद्यमान हकारस्य पूर्वसवर्णः वा विकल्पेन भवति इति। तत्र गकारः पूर्वनिमित्तं वर्तते। तत्सवर्णाः वर्णाः नाम ख ख ग घ ङाः पञ्च। तेषां हकारेण स्थानिना स्थानतः आन्तर्यं तावत् वर्तते एव अकुहविसर्जनीयानां कण्ठः इत्युक्तत्वात्। एवं आभ्यन्तरप्रयत्नसाम्यम् अपि पञ्चानां हकारेण वर्तते वा इति चेत् न विद्यते। कुतः? तत्र हकारस्य तावत् विवृतप्रयत्नः वर्तते। एतेषां वर्णानाम् अर्थात् ख ख ग घ ङ एतेषां वर्णानां तावत् स्पृष्टं प्रयतनं वर्तते। अतः अत्रापि किं कर्तव्यं? यत्र तत्र किं कर्तव्यम्? आन्तरतम्यपरीक्षायाम् उपयुज्यन्ते वाक्यप्रयत्नः इत्युक्तत्वात् अत्र आन्तरतम्यपरीक्षा कर्तव्या। तथा च तत्र वाक्यप्रयत्नतः
आन्तर्यम् आदाय पञ्चसु अन्यतमवर्णः भवति इति व्यवस्थां कर्तव्यं। तदेव भट्टोजिदीक्षितमहोदयः करोति। तत्र वक्ति घोषवतः नादवतः महाप्राणस्य संवृतकण्ठस्य हस्य तादृशः वर्गचतुर्थः एव आदेशः इति। अर्थात् अयम् अभिप्रायः स्थानीभूतः हकारः घोषनाद संवार महाप्राणाख्य प्रयत्न चतुष्टयवान् भवति। तस्य ख ख ग घ ङेषु प्रथम तृतीय पंचमाः वर्णाः न साम्याः भवन्ति, न सदृशाः भवन्ति। कुतः? तेषाम् अल्पप्राणत्वात्। द्वितीयः खकारः चतुर्थः घकारः अपि महाप्राणप्रयत्नवन्तौ, परन्तु द्वितीयः खकारः न तत्र सदृशः भवति, सदृशवर्णः न भवति। कुतः इत्युक्ते तस्य अघोषश्वासविवारप्रयत्नकत्वात्। परन्तु घोषनाद महाप्राणसंवृतकण्ठः वर्तते हकारः, अस्य तु ककारस्य तावत् अघोषश्वासविवारप्रयत्नकत्वात् न सदृशः भवति। चतुर्थवर्णः यः वर्तते घकारः, सः सदृशः भवति। कुतः इत्युक्ते तस्यापि घोषनादसंवार महाप्राणप्रयत्नवान् वर्तते घकारः। अतः स एव घकारः हकारस्य आदेशः भवति इति कृत्वा तत्र वाग्हरिः इत्यत्र वाग्घरिः इति रूपं भवति। हकारस्य घकारे कृते वाग्घरिः इति भवति। तत्र वा इति विकल्पेन उक्तवन्तः। अतः यदि तत्र पूर्वसवर्णः न भवति तदा तावत् वाग्हरिः इत्येव तिष्ठति इत्यभिप्रायः। एवम् अग्रिमसूत्रं वर्तते षष्चोटी इति। षष्चोटी शः छः अटि, शः छः अटि इति त्रिपदात्मकं सूत्रं वर्तते। तत्र झयः इति झयोः अन्यतरस्याम् इति पदम् अनुवर्तते। तथा च एवमेव नपदान्ताट्टोरनाम् इति सूत्रेण पदान्तादित्यपि अनुवर्तते। तथा च तत्र किं भवति, पदान्तात् झयः, झयः इति पञ्चमी, अतः परस्य इति लभ्यते। पदान्तात् झयः परस्य, शः इति षष्टि, तथा च शस्य छः इति प्रथम, छकारः वा स्यात् अन्यतरस्याम् इत्यनुवर्तते। तथा च कदा अटिपरे इति, अड्वर्णे परे तत्र किं भवति, छत्वं भवति इत्यर्थः। इदानीं पश्यतु, तत्र उदाहरणं किमिति पश्यामः। तत्र उदाहरणं तावद्वर्तते तत् शिवः इत्यस्ति। तत् शिवः इति, तत्र तत् शिवः इत्यस्ति खलु, तदा किं भवति, तत् इत्यत्र विद्यमान तकारस्य जलां जशोन्ते इति जष्ट्वं भवति। यथा वाक् इत्यत्र घकारः भवति, तद्वत् तृतीयवर्णः भवति तज् शिवः इति भवति। इदानीं तज् शिवः इत्यस्ति, तज् नैव तद् शिवः इति। तद् शिवः इत्यवस्थायां तद् इत्यत्र दकारस्य इदानीं किं वक्ति, स्तोहोश्चुनाश्चुः इत्यस्ति सूत्रम्। स्तोहोश्चुनाश्चुः इति सूत्रेण अत्र किं भवितव्यं, चकारः अर्थात् दकारस्य जकारः आदेशः भवितव्यः। कुतः? स्तोः अर्थात् सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गाभ्यां योगे सकारतवर्गौ स्तः इति स्तोहोश्चुनाश्चुः इत्यत्र व्याख्यानं कृतं वर्तते। तथा च श्चुत्वम् अत्र आवश्यकं। तदा एवञ्च अत्र
तद् शिवः इत्यवस्थायां ष्ठुत्वस्यापि प्रसक्तिः वर्तते। एवमेव षष्ठोटी इति सूत्रेण षकारस्य छकारः अपि कर्तुं शक्यते। कः आगच्छति प्रथमम् इति चेत् अत्र दस्य चुत्वमेव भवति इत्यभिप्रायः। चुत्वमेव भवति। कुतः इत्युक्ते असिद्धत्वात् इति। असिद्धत्वात् उत्तरत्र इदं सूत्रं वर्तते इत्येव न ज्ञायते तत् सूत्रं स्तोः सुनाष्टुः इति। अतः तत्सूत्रेण पूर्वमेव किं भवति ष्ठुत्वं भवति। तथा च ष्ठुत्वं भवति चेत् तदा तज् शिवः इत्यस्ति। तज् शिवः इति तज् शिवः इत्यवस्थायाम् इदानीं किं भवति इत्युक्ते इदानीं षष्ठोटी इति सूत्रेण षकारस्य छत्वस्य प्रसक्तिः वर्तते। यदा षकारस्य छकारस्य प्रसक्तिः वर्तते तस्मिन्नेव काले खरि च इति सूत्रेण खरि परे जलां चरः स्युः इति तत्रैव वक्ति। खरि परे जलां चरः स्युः इति। खर्वर्णे परे झल् वर्णानां चर् वर्णाः अर्थात् अत्रापि खरि इति सूत्रे एव वर्तते। एवं झलामिति झलां जशोन्ते इति सूत्रेण झलामित्यनुवर्तते। एवं चरः इति अभ्यासे चर्चा इति सूत्रेण चर् इत्यनुवर्तते। तथा च खरिपरे जलां चरः स्युः इति। तथा च इदानीं किं भवति जकारस्य चकारः भवति। जकारस्य चकार अर्थात् प्रथमवर्णः भवति। तदा किं भवति तच् तच् शिवः इत्यस्ति। तच् शिवः इत्यवस्थायाम् इदानीं किं भवति षष्ठोटी इति सूत्रेण यद्यपि तत्र खरिच इत्यनेन चर्त्वस्य प्रसक्तिः एवं छत्वस्य षष्ठोटी इत्यनेन छत्वस्य प्रसक्तिः वर्तते। परन्तु तत्र असिद्धत्वात् प्रथमं किं भवति खरिच इति सूत्रेण चर्त्वं भवति। तथा च तज् इत्यत्र तच् इति भवति। तच् शिवः इत्यवस्थायाम् इदानीं षष्ठोटी इति सूत्रेण अटिपरे पदान्तात् झयः परस्य शस्य छः वा अटि इत्युक्तत्वात् अत्र छत्वं भवति। छत्वं भवति चेत् तदा रूपं किं भवति तच् शिवः तच्छिवः इति रूपं भवति। यदा तु तत्र छकारः विकल्पः इत्युक्तवन्तः छकार अभावपक्षे तावत् पूर्ववदेव सर्वमपि कार्यं कर्तव्यं परन्तु तत्र षकारः एव तिष्ठति। तच् शिवः इति रूपं सिद्ध्यति इत्यभिप्रायः। तत्र वार्तिकः वदति छत्वममीति वाच्यम् इति। छत्वं यद्यपि सूत्रे अटिपरे एव छत्वम् इत्युक्तवन्तः परन्तु अत्र वक्ति अमिपर्यन्तं धावनं कर्तव्यम् इति वार्तिककारः। कुतः तस्य उदाहरणं पश्यतु। तत् श्लोकेन इत्यस्ति। तत् श्लोकेन इति। तत् श्लोकेन इत्यत्र छकार अर्थात् षकारात् परे यः लकारः वर्तते सः अड्वर्णेषु नान्तर्भवति लकारः। कुतः हयवरट् इत्यत्र इति पर्यन्तम् एव अट्वर्णाः भवन्ति ऐवुण्नित्यारभ्य हयवरट् पर्यन्तं। परन्तु लकारः तावत् अड्वर्णेषु नान्तर्भवति परन्तु तस्मिन् वर्णे परे अपि छत्वम् अपेक्षितम्। अतः वार्तिककारः वक्ति तत् श्लोकेन इत्यत्र षकारात् परे लकारे परे अपि अर्थात् अं वर्णपर्यन्तं यदि वर्णाः भवन्ति चेत् तदा अपि छत्वं कर्तव्यम् इति। तथा च पूर्ववदेव अत्रापि तत् इत्यत्र दकारः आगच्छति। तत्र दकारस्य चुत्वेन किं भवति जकारः भवति। जकारे सति चर्त्वेन जकारस्य चकारः भवति। तदा च तच् श्लोकेन इत्यस्ति तदा छत्वं भवति अनेन वार्तिकेन। तथा च तच्छ्लोकेन इति विकल्प इत्युक्तत्वात् अत्रापि तच्छ्लोकेन इति रूपं भवति। अमि इति किम् अमि इति किमर्थम् उक्तवन्तः अं पर्यन्तम् इति। अटु इत्येव अलम् इत्युक्ते यदि अर्थात् अटीति न अमि इति किमर्थम् अलि इति वदतु इति चेत् अलि इति यदि वदामः तर्हि वाक् श्चोतति इत्यस्ति। वाक् श्चोतति
च्योतति इत्यत्र तावत् शकारात् परे चकारः वर्तते, चकारः अं वर्णेषु नान्तर्भवति। यदि तस्यापि ग्रहणं स्यात् अल् इति यदि वदामः तर्हि तदा अत्रापि शकारस्य छत्वं स्यात्, परन्तु तत्र छत्वं न इष्टम् अस्माकम्, अतः तत्र न भवति इत्यभिप्रायः। एवम् अवगतं वा? भवतु। अद्य अलं श्वः कुर्मः पुनः। व्यासाय भवनाशाय श्रीशाय गुणराशय हृदय शुद्ध विद्याय बुद्धाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्ण पूजा मुनिं विश्वे समिष्टं वन्दे परिव्राट चक्रवर्तीनं। हरे नमः।